इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। सञ्चारसाथी चलदूरभाषीय तन्त्रांशस्य वर्धमानस्य स्वीकार्यता दृष्ट्या सर्वकारेण दूरवाण्याम् अस्य तन्त्रांशस्य पूर्वस्थापनम् अनिवार्यं न कर्तुं निर्णयः कृतः। प्रधानमन्त्रिणा नरेन्द्रमोदिना दिव्याङ्गजनानां कृते सम्मानं, सुलभतां, समानावकाशाः च सुनिश्चेतुं सर्वकारस्य सङ्कल्पं पुनः दृढीकृतम्। सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अवदत् यत् मिथ्या वार्ता लोकतन्त्रस्य कृते विभीषिका अस्ति। सः अवदत् यत् सर्वकारः भारतीय प्रेस् परिषत् च उभावपि कस्यापि टीवी वाहिन्याः वार्तापत्रस्य वा विरुद्धं प्राप्तपरिवादान् सक्रियतया पश्यन्तौ स्तः। अपि च पुरुष क्रिकेट क्रीडायां रायपुरनगरस्य शहीद वीर नारायण सिंह अन्ताराष्ट्रिय क्रीडाङ्गणे तिसृषु एकदिवसीय क्रीडाशृङ्खलासु द्वितीयायां क्रीडायां दक्षिणाफ्रिका देशस्य सम्मुखे भारतेन 59,अधिक 300 धावनाङ्कानां लक्ष्यं स्थापितम्। अथ वार्ताः विस्तरेण। सञ्चारसाथी चलदूरभाषीय तन्त्रांशस्य वर्धमानस्य स्वीकार्यतायाः दृष्ट्या सर्वकारेण दूरवाण्याः निर्मातृभ्यः अस्य तन्त्रांशस्य पूर्वस्थापनम् अनिवार्यं न कर्तुं निर्णयः कृतः अस्ति। सर्वकारेण स्पष्टीकृतं यत् नागरिकाः यदा इच्छन्ति तदा तन्त्रांशं निष्कासयितुं शक्नुवन्ति, तथा च तन्त्रांशे उपयोक्तॄणां रक्षणम् अतिरिच्य अन्यत् किमपि कार्यं नास्ति इति। सञ्चारमन्त्रालयेन एकस्मिन् वक्तव्ये उक्तं यत् अद्यावधि 4.1 कोटि जनाः उपयोक्तारः सञ्चारसाथी तन्त्रांशं स्थापितवन्तः। केन्द्रीय सञ्चारमन्त्री ज्योतिरादित्य सिन्धिया अद्य विपक्षस्य गूढचर्यायाः आरोपान् निराकृतवान्। सः अवदत् यत् सञ्चारसाथी ऐप् द्वारा गूढचर्या न सम्भवः न भविष्यति इति। अद्य लोकसभायाम् एकस्य प्रश्नस्य प्रत्युत्तरे श्रीसिन्धियावर्यः स्पष्टं कृतवान् यत् उपयोक्तारः स्वसौख्येन पञ्जीकरणं कृत्वा अस्य लाभान् प्राप्तुम् ऐप् इत्येतं सक्रियं कर्तुं शक्नुवन्ति, तथा च ते कदापि स्वस्य उपकरणात् तत् निष्क्रियं निष्कासयितुं वा शक्नुवन्ति। सः अवदत् यत् नरेन्द्रमोदिनः प्रशासनेन नागरिकान् कपटक्रियाकलापात् रक्षयितुम् एषा सुविधा प्रदत्ता अस्ति। संचार साथी पोर्टल की हमने शुरुआत की थी 2023 में और संचार साथी ऐप का प्रयोग हमने 2025 में शुरुआत किया। संचार साथी एक ऐसा ऐप है जिसके आधार पर जन भागीदारी के आधार आज देश की एक एक जनता और नागरिक अपने आप को सुरक्षित रख सकता है फ्रॉड से, स्टोलन मोबाइल से, अपने स्टोलन मोबाइल को रिकॉर्ड कर सकता है, रिपोर्ट कर सकता है। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य अवदत् यत् समाजं यथार्थरूपेण विकसितः तदा एव वक्तुं शक्यते यदा दिव्याङ्गजनैः सह समानव्यवहारः भवेत्। सा वोचत् यत् तेषां प्रति अनुकम्पया न अपितु आदरेण सम्मानेन च व्यवहारः करणीयः। राष्ट्रपतिः नवदिल्ल्यां दिव्याङ्गजनानां सशक्तीकरणस्य राष्ट्रियपुरस्काराणां समये एतदुक्तवती। अस्मिन् कार्यक्रमे सा निःशक्तजनानां शक्तीकरणार्थं व्यक्तीनां संस्थानां च अनुकरणीयप्रयासानां कृते राष्ट्रियपुरस्कारान् प्रदत्तवती। कार्यक्रमं सम्बोधयन्ती राष्ट्रपतिः प्रोक्तवती यत् तेषाम् अविश्वसनीय उपलब्धयः सर्वेषां कृते प्रेरणा सन्ति। विशेषतः क्रीडायाः माध्यमेन तेषाम् उन्नत्यै सर्वकारस्य भूमिकामपि प्रकाशितवती। समाज और सरकार की सजगता और सक्रियता के परिणाम स्वरूप वर्ष 2024 में पैरालंपिक्स में हमारे खिलाड़ियों ने 29 पदक प्राप्त किए थे। दिव्यांग खिलाड़ियों के लिए विश्व स्तरीय सुविधाओं और प्रतिस्पर्धाओं को आयोजन करके सरकार द्वारा प्रतिभाशाली खिलाड़ियों की प्रतिभा को निखारने के अनेक प्रयास किए जा रहे हैं। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना दिव्याङ्गजनानां कृते सम्मानं सुलभतां समानावकाशाः च सुनिश्चेतुं सर्वकारस्य सङ्कल्पं पुनः दृढीकृतम्। सामाजिकपटले लिखिते सन्देशे श्रीमोदी अवदत् यत् दिव्याङ्गजनाः स्वस्य सृजनात्मकतायाः दृढनिश्चयस्य च माध्यमेन विविधक्षेत्रेषु उत्कृष्टतां प्राप्तवन्तः। श्रीमोदी अवदत् यत् भारते विविधिद्वारा सुलभ संरचनायाः माध्यमेन समावेशे शिक्षानीतेः माध्यमेन सहायकप्रौद्योगिकीनां नवप्रकल्पानां माध्यमेन च दिव्याङ्गजनकल्याणाय प्रतिबद्धतां दृढीकृतवान्। सूचना प्रसारण मंत्री अश्विनी वैष्णवः अवदत् यत् मिथ्या वार्ता लोकतन्त्रस्य कृते विभीषिका अस्ति। सः सामाजिकपटलेषु मिथ्यावार्तासु तथा एआई द्वारा निर्मितेषु गहन मिथ्यावार्तासु कठोरकार्याचरणस्य आवश्यकतायाः विषये अवधानं प्रदत्तवान्। अद्य लोकसभायां प्रश्नकाले प्रत्युत्तरे श्रीवैष्णवः अवदत् यत् एआई इत्यनेन उत्पद्यमानानां गहन मिथ्याचरणाम् अभिज्ञानार्थं तेषां विरुद्धं कार्याचरणाय च नूतनः प्रारूप नियमः प्रकाशितः अस्ति। सः अवदत् यत् सर्वकारः भारतीय प्रेस परिषद च उभावपि कस्यापि टीवी वाहिन्याः वार्तापत्रस्य वा विरुद्धं प्राप्तपरिवादान् सक्रियतया पश्यन्तौ स्तः। हमें सोशल मीडिया पर, फेक न्यूज पर, एआई जनरेटेड डीप फेक पर स्ट्रिक्ट एक्शन लेने की जरूरत है। जिस तरह से सोशल मीडिया प्लेटफॉर्म्स का उपयोग करके एक तरीके से कई ऐसे इकोसिस्टम बन गए जो कि भारत के संविधान को फॉलो नहीं करना चाहते, बहुत तरह से इस पार्लियामेंट द्वारा बनाए हुए कानून को भी पालन नहीं करना चाहते, उसमें स्ट्रिक्ट एक्शन लेने की और कड़े नियम बनाने की सख्त जरूरत है। विश्व ऋतु संघटनेन WMO इत्यनेन एशिया महाद्वीपे प्रचण्डवृष्ट्या प्राणघातक जलप्लावनस्य सञ्चेतना प्रसारिता। विनाशकारी प्रावृटवृष्ट्या उष्णकटिबन्धीय चक्रवातेन च दक्षिण-दक्षिणपूर्व एशिया खण्डेषु विनाशकारी जलप्लावनं जातम्। शतशः जनाः मृताः, समुदायाः विस्थापिताः, प्रमुखाः आर्थिकावधानं च जातम् इति विश्व ऋतु संघटनेन WMO इत्यनेन मंगलवासरे जिनेवा नगरे संयुक्तराष्ट्रसंघस्य वार्ताहर सम्मेलने उक्तम्। WMO अधिकारिणा क्लेयर नूलिस इत्येषा अकथयत् यत् फिलीपीन्स, थाईलैंड, वियतनाम, श्रीलंकादेशाः च इत्येतेषु देशेषु सर्वाधिकं प्रभाविताः सन्ति। रेलमन्त्री अश्विनी वैष्णवः अवदत् यत् अमृत भारत स्थानक योजनया 75% रेलस्थानकानां कार्यं पूर्णम्। लोकसभायाम् एकस्य प्रश्नस्य लिखित प्रत्युत्तरे श्रीवैष्णवः अवदत् यत् एषा योजना प्रतीक्षालयः, शौचालयः, आसनव्यवस्था, पेयजलानि, वाहनस्थापनक्षेत्राणि तथा दिव्याङ्गजनानां कृते सुविधाभिः सह रेलस्थानकानाम् उन्नतीकरणे केन्द्रिता अस्ति। केन्द्रीय खाद्य सार्वजनिक वितरण उपभोक्तृ कार्यमन्त्रिणा प्रह्लाद जोशी इत्यनेन उक्तं यत् सम्पूर्णे देशे प्रायः 100% खाद्यापूर्तिपत्राणि अधुना डिजिटल रूपेण सन्ति इति। लोकसभायाम् अद्य प्रश्नोत्तरकाले अनुपूरक प्रश्नानाम् उत्तराय श्री जोशी अवदत् यत् प्रायः सर्वे 20.58 कोटिषु गृहेषु खाद्यापूर्तिपत्राणि डिजिटली कृतानि सन्ति। असौ उक्तवान् यत् प्रशासनं प्रधानमन्त्री निर्धन कल्याण अन्न योजनायाः अन्तर्गतं लाभार्थिभ्यः निःशुल्कम् अन्नं ददाति, यत् 49-2000 प्रवर्तते इति। अस्याः योजनायाः अन्तर्गतं योग्याः परिवाराः प्रति व्यक्ति प्रति मासं 5 किलोग्राम निःशुल्कम् अन्नधान्यं प्राप्नुयुः। 2020 में कोविड के समय से लेके 2029 तक प्रधानमंत्री गरीब कल्याण अन्न योजना के तहत हम सबको अनाज बांट रहे हैं। ऑल 20.58 करोड़ रेशन कार्ड्स एंड 7.2 करोड़ बेनिफिशियरीज आर डिजिटाइज्ड। आज ऑलमोस्ट 100% डिजिटाइजेशन करके हम आगे बढ़ रहे हैं।
पुरुष क्रिकेट क्रीडायां तिसृषु एकदिवसेषु क्रीडाशृङ्खलासु द्वितीयायां क्रीडायां दक्षिणाफ्रिकादेशस्य सम्मुखे भारतेन 49,300 धावनाङ्कानां लक्ष्यं स्थापितम् इति वार्ताः।